भक्तों, भगवान सूर्यदेव एकमात्र ऐसे देवता हैं जो हर सुबह हमें दर्शन देते हैं। उनसे जुड़ना सबसे सरल है क्योंकि वही एकमात्र देवता है जिनका दर्शन आप हर सुबह प्राप्त कर सकते हैं। भक्तों, हम आपको आज जो भगवान सूर्यदेव का मंत्र बताने जा रहे हैं, इस मंत्र का जाप या श्रवण करने से मानसिक और शारीरिक ऊर्जा में वृद्धि होती है, आलस्य, तनाव और भय से मुक्ति मिलती है, नेत्र रोग और त्वचा रोगों में लाभकारी होती है, आत्मबल और भाग्य की वृद्धि होती है, पापों का क्षय होता है और जीवन में सकारात्मकता बढ़ती है। स्नान के बाद तांबे के लोटे में जल, लाल पुष्प और चावल डालें। 3, 7 या 11 बार इस मंत्र को श्रद्धा से जपें। इस मंत्र का जाप करने से मानसिक रूप से आप स्वस्थ होंगे, जीवन में आपके उजाला आएगा और आपको जो भी चाहिए वह सब कुछ प्राप्त हो जाएगा। तो चलिए देर किस बात की, मंत्र को शुरू करते हैं। मंत्र कुछ इस प्रकार है। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं। प्रणोत्युस्मे दिवाकरम्। जपाकुसुमसकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं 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 प्रणोत्युस्मे दिवाकरम्। जपाकुसुंसकांसं काश्यपेयं महाहुतिं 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 तमोरिं सर्वपापघ्नं प्रणोत्युस्मे दिवाकरम्। जपाकुसुमसकांसं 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 काश्यपेयं महाहुतिं तमोरिं सर्व। सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं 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 सर्वपापघ्नं। प्रणोत्युस्मे दिवाकरम्। जपाकुसुमसकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं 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 प्रणोत्योऽस्मि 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 दिवाकरम्। जपाकुसुमसकांसं काश्यपेयं महाहुतिं तमोरिं सर्वपापघ्नं प्रणोत्युस्मे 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 दिवाकरम्। जपाकुसुमसकांसं काश्यपेयं महाहुतिं तमोरिं। सर्वपापघ्नं प्रणोत्युस्मे दिवाकरम्। जपाकुसुमसकांसं काश्यपेयं महागुतिं तमोरिं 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 सर्वपापघ्नं प्रणोत्युस्मे दिवाकरम्।